सदा बालरूपापि विघ्नात्रिहन्त्री महातन्धिवक्त्रापि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियङ्कापि कल्याणमूर्तिः। न जानामि शब्दं न जानामि चार्धं न जानामि पत्यं न जानामि गत्यं चिदेका षडास्या हृदित्योदधे मे मुखान्निःसरन्ते गिरश्चाभिचित्रम्। मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम्। यदा सन्निधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम्। यथाब्धेस्तरङ्गालयं यान्ति तुङ्गा तथैवाभवतः सन्निधौ सेवतामि इतीवोर्मिपङ्क्तीर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे कुहं तम्।